श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद्भगवद्गीता शांकर भाष्यम उपोद्घातः नारायणः परो व्यक्तात् अंडमव्यक्तसंभवम् अंडस्यान्तस्त्विमे लोकाः सप्तद्वीपा च मेदिनी। सह भगवान् सृष्ट्वा इदं जगत् तस्य च स्थितिं चिकीर्षुः मरीचि आदीन् अग्रे सृष्ट्वा प्रजापतिन् प्रवृत्तिलक्षणधर्मं ग्राहयामास वेद उक्तम्। ततः अन्यान् च सनक सनन्दन आदीन् उत्पाद्य निवृत्ति लक्षण धर्मं ज्ञान वैराग्य लक्षणं ग्राहयामास। द्विविधं हि वेदोक्तः धर्मः प्रवृत्ति लक्षणः निवृत्ति लक्षणः च। जगतः स्थिति कारणं प्राणिनां साक्षात् अभ्युदय निःश्रेयस हेतुः। यः सः धर्मः ब्राह्मणाद्यैः वर्णिभिः आश्रमीभिः च श्रेयोर्थिभिः अनुष्ठीयमानः दीर्घेन कालेन अनुष्ठातॄणां काम उद्भवात् हीयमान विवेक विज्ञान हेतुकेन अधर्मेण अभिभूयमाने धर्मे प्रवर्धमाने च अधर्मे जगतः स्थितिं परिपिपालयिषुः सः आदिकर्ता नारायण आख्यः विष्णुः भौमस्य ब्रह्मणः ब्राह्मणत्वस्य रक्षणार्थं देवक्यां वासुदेवात् अंशेन कृष्णः किल संबभूव। ब्राह्मणस्य हि रक्षणे रक्षितः स्यात् वैदिकः धर्मः। तत् अधीनत्वात् वर्ण आश्रम भेदानाम् सह च भगवान् ज्ञान ऐश्वर्य शक्ति बल वीर्य तेजोभिः सदा संपन्नः त्रिगुण आत्मिकां स्वां मायां मूल प्रकृतिं वशीकृत्य अजः अव्ययः भूतानां ईश्वरः नित्यशुद्ध बुद्ध मुक्त स्वभावः अपि सन् स्वमायया देहवान् इव जातः इव च लोक अनुग्रहं कुर्वन् लक्ष्यते। स्वप्रयोजन अभावेपि भूत अनुजिगृक्षया वैदिकं धर्मद्वयम् अर्जुन शोकमोह महा उदधौ निमग्नाय उपदिदेश। गुण अधिकैः हि गृहीतः अनुष्ठीयमानः च धर्मः प्रचयं गमिष्यति इति। तं धर्मं भगवता यथा उपदिष्टं वेदव्यासः सर्वज्ञः भगवान् गीता आख्यैः
सप्तभिः श्लोकशतैः उपनिब उपनिबबन्धः उपनिबबन्ध तत् इदं गीताशास्त्रम् समस्तवेदार्थसारसङ्ग्रहभूतं दुर्विज्ञेय अर्थम् तत् अर्थ आविष्करणाय अनेकैः विवृतपदपदार्थवाक्यार्थन्यायम् अपि अत्यन्तविरुद्ध अनेक अर्थत्वेन लौकिकैः गृह्यमानम् उपलभ्य अहं विवेकतः अर्थनिर्धारणार्थं संक्षेपतः विवरणं करिष्यामि। तस्य अस्य गीताशास्त्रस्य संक्षेपतः प्रयोजनं परं निःश्रेयसं सहेतुकस्य संसारस्य अत्यन्त उपरमलक्षणम् तच्च सर्वकर्मसन्न्यासपूर्वकात् आत्मज्ञाननिष्ठारूपात् धर्मात् भवति। तथा इयम् एव गीतार्थं धर्मम् उद्दिश्य भगवता एव उक्तं स हि धर्मः सुपर्याप्तः ब्रह्मणः पदवेदने इति अणुगीतासु। तत्र एवं च उक्तं न एव धर्मी न च अधर्मी न च एव हि शुभ अशुभि यः स्यात् एकासने लीनः तूष्णीं किंचित् अचिन्तयन् इति ज्ञानं सन्न्यासलक्षणम् इति च इह अपि च अन्ते उक्तम् अर्जुनाय सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अभ्युदय अर्थः अपि यः प्रवृत्तिलक्षणधर्मः वर्णान् आश्रमाञ्च उद्दिश्य विहितः सः देव आदिस्थान प्राप्ति हेतुः अपि सन् ईश्वर अर्पण बुद्ध्या अनुष्ठीयमानः सत्वशुद्धये भवति फलम् अभिसन्धिवर्जितः शुद्धसत्त्वस्य च ज्ञाननिष्ठा योग्यता प्राप्तिद्वारेण ज्ञान उत्पत्ति हेतुत्वेन च निःश्रेयस हेतुत्वम् अपि प्रतिपद्यते तथा च इमम् अर्थम् अभिसन्धाय वक्ष्यति ब्रह्मणि आधाय कर्माणि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये इति इमं द्विप्रकारं धर्मं निःश्रेयसप्रयोजनं परमार्थतत्त्वं च वासुदेव आख्यं परं ब्रह्म अभिधेयभूतं विशेषतः अभिव्यञ्जयत् विशिष्टप्रयोजनसम्बन्ध अभिधेयवय अभिधेयवै गीताशास्त्रम् यतः तत् अर्थविज्ञाने समस्तपुरुषार्थसिद्धिः अतः तत् विवरणे यत्नं क्रियते मया श्रीमद्भगवद्गीता शांकर भाष्य प्रथमोऽध्यायः from here entire first chapter starts on first chapter Bhagavan has not commented anything so I am not going to read the shlokas here the purpose is to read Bhagavan Adi Shankaracharyaji's bhashya. Now Bhagavan started his bhashya from here. Atra tu after second chapter 10th number shloka Bhagavan started. So far introduction has been given. Now Bhagavan is going to prove or say something else. Atra दृष्ट्वा तु पाण्डव अनीकम् इति आरभ्य
यावत् न योत्से इति गोविन्दम् उक्त्वा तूष्णीं बभूवः इति एतद् अन्तः प्राणिनां शोकमोह आदि संसार बीजभूत दोष उद्भव कारण प्रदर्शनार्थत्वेन व्याख्येयः ग्रन्थः। तथा हि अर्जुनेन राज्य गुरुपुत्र मित्र सुहृत् स्वजन संबंधि बांधवेषु अहम एतेषां मम एते इति एवं प्रत्यय निमित्त स्नेह विच्छेद आदि निमित्तौ आत्मनः शोकमोहौ प्रदर्शितौ कथं भीष्मम् अहं संख्ये इत्यादिना शोकमोहाभ्यां हि अभिभूतविवेकविज्ञानः स्वतः एव क्षत्रधर्मे युद्धे प्रवृत्तः अपि तस्मात् युद्धात् उपरराम परधर्मं च भिक्षाजीवन आदिकं कर्तुं प्रववृते तथा च सर्वप्राणिनां शोकमोह आदि दोष आविष्टचेतसां स्वभावतः एव स्वधर्म परित्यागः प्रतिषिद्ध सेवा च स्यात् स्वधर्मे प्रवृत्तानाम् अपि तेषां वाङ् मनः काय आदीनां प्रवृत्तिः फल अभिसन्धि पूर्वका एव साहंकारा च भवति तत्र एवं सति धर्म अधर्म उपचयात इष्ट अनिष्ट जन्म सुख दुख आदि प्राप्ति लक्षणः संसारः अनुपरतः भवति इति इति अतः संसार बीजभूतौ शोकमोहौ तयोः च सर्वकर्म संन्यास अपूर्वकात् आत्मज्ञानाच्च अन्यतः निवृत्तिः इति तत् उपदिदिक्षुः सर्वलोक अनुग्रहार्थम् अर्जुनं निमित्तीकृत्य आह भगवान् वासुदेवः अशोचान् इत्यादि अत्र केचित् आहुः सर्वकर्म संन्यास पूर्वकात् आत्मज्ञान निष्ठा मात्रात् एव कैवल्यात् कैवल्यं न प्राप्यते एव किम तर्हि अग्निहोत्र आदि श्रौत स्मार्त कर्म सहिता ज्ञानात् कैवल्य प्राप्तिः इति सर्वासु गीतासु निश्चितः अर्थः इति ज्ञापकं च आहुः अस्य अर्थस्य अथ चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि कर्मणि एव अधिकारः ते कुरु कर्म एव तस्मात् त्वम् इत्यादि हिंसा आदि युक्तत्वात् वैदिकं कर्म अधर्माय इति इयम् अपि आशंका न कार्या कथम् क्षात्रं कर्म युद्धलक्षणम् गुरुभ्रातृपुत्र आदि हिंसा लक्षणम् अत्यन्तं क्रूरम् अपि स्वधर्म इति कृत्वा न अधर्माय तत् अकरणे च ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि इति ब्रुवता यावत् जीवादि श्रुतिचोदितानां पशु आदि हिंसा लक्षणानां च कर्मणां प्राक् एव न अधर्मत्वम् इति सुनिश्चितम् उक्तं भवति इति तत् असत् ज्ञानकर्मनिष्ठयोः विभागवचनात् बुद्धिद्वय आश्रययोः अशोचान् इत्यादीना भगवता यावत् स्वधर्मम् अपि च अवेक्ष इति एतत् अन्तेन ग्रन्थेन यत् परमार्थ आत्मतत्त्वनिरूपणं कृतं तत् सांख्यम् तत् विषया बुद्धिः
आत्मनः जन्मादि षड्विक्रिया अभावात् अकर्ता आत्मा इति प्रकरणार्थनिरूपणात् या जायते सा सांख्या बुद्धिः। सा येषां ज्ञानिनाम् उचिता भवति ते सांख्याः। एतस्याः बुद्धेः जन्मनः प्राक् आत्मनः देहादिव्यतिरिक्तत्व कर्तृत्व भोक्तृत्व आदि अपेक्षः धर्म अधर्म विवेकपूर्वक पूर्वकः मोक्ष साधन अनुष्ठान लक्षणः योगः तत्विषया बुद्धिः योग बुद्धिः। या येषां कर्मिणाम् उचिता भवति ते योगिनः। तथा च भगवता विभक्ते द्वे बुद्धि निर्दिष्टे येषां ते भीता सांख्ये बुद्धिः योगे तु इमां शृणु इति। तयोः च सांख्यबुद्धि आश्रयाणां ज्ञानयोगेन निष्ठां सांख्यानां विभक्तां वक्ष्यति पुरा वेद आत्मना मया प्रोक्ता इति। तथा च योग बुद्धि आश्रयां कर्मयोगेन निष्ठां विभक्तां वक्ष्यति कर्मयोगेन योगिनाम् इति। एवं सांख्य बुद्धिं योग बुद्धिं च आश्रित्य द्वे निष्ठे विभक्ते भगवता एव उक्ते ज्ञानकर्मणोः कर्तृत्व अकर्तृत्व एकत्व अनेकत्व बुद्धि आश्रययोः युगपत् एक पुरुष आश्रयत्व असंभवं पश्यताम्। यथा एतद् विभागवचनं तथा एव दर्शितं शातपथिये ब्राह्मणे। एतम् एव प्रव्राजिनः लोकम् इच्छन्तः ब्राह्मणाः प्रव्रजन्ति इति। सर्वकर्मसन्न्यासं विधाय तच्छेषेण किं प्रजया करिष्यामः येषां न अयम् आत्मा अयं लोकः। तत्र च प्राक् दारपरिग्रहात् पुरुषः आत्मा प्राकृतः धर्मजिज्ञासा उत्तरकालं लोकत्रयसाधनं पुत्रं द्विप्रकारं च वित्तं मानुषं दैवं च। तत्र मानुषं कर्मरूपं पितृलोकप्राप्तिसाधनं विद्यां च दैवं वित्तं देव लोक प्राप्ति साधनम् सः अकामयत इति अविद्या कामवतः एव सर्वाणि कर्माणि श्रौत आदीनि दर्शितानि तेभ्यः व्युत्थाय प्रव्रजन्ति इति। व्युत्थानम् आत्मानम् एव लोकम् इच्छतः अकामस्य विहितम्। तत् एतद् विभागवचनम् अनुपपन्नं स्यात् यदि श्रौत कर्म ज्ञानयोः समुच्चयः अभिप्रेतः स्यात् भगवतः। न च अर्जुनस्य प्रश्नः उपपन्नः भवति जायसी चेत् कर्मणस्ते इत्यादिः। एकपुरुष अनुष्ठेयत्व असंभवम् बुद्धिकर्मणोः भगवता पूर्वम् अनुक्तं कथम् अर्जुनः अश्रुतं बुद्धेः च कर्मणः जायस्त्वं भगवती अध्यारोपयेत् मृषा एव जायसी चेत् कर्मणः ते मता बुद्धिः इति। किंच यदि बुद्धिकर्मणोः सर्वेषां समुच्चयः उक्तः स्यात् अर्जुनस्य अपि सः उक्त एव इति। यत् श्रेयः एतयोः एकं तत्मे ब्रूहि सुनिश्चितम् इति। कथम् उभयोः उपदेशे सति अन्यतरै विषयः एव प्रश्नः स्यात्। न हि पित्तप्रशमन अर्थिनः
वैद्येन मधुरं शीतलं च भोक्तव्यम् इति उपदेष्टे तयोः अन्यतरत् पित्तप्रशमनकारणं ब्रूहि इति प्रश्नः सम्भवति। अथ अर्जुनस्य भगवत् उक्तवचन अर्थविवेक अनवधारण निमित्तः प्रश्नः कल्प्येत। तथा अपि भगवता प्रश्नम् अनुरूपं प्रतिवचनं देयम्। मया बुद्धिकर्मणोः समुच्चयः उक्तः किमर्थम् इत्थं त्वं भ्रान्तः असि इति। न तु पुनः प्रतिवचनम् अननुरूपं पृष्ठात् अन्यत् एव द्वे निष्ठे मया पुरा प्रोक्ते इति वक्तुं युक्तम्। न अपि स्मार्तेन एव कर्मणा बुद्धेः समुच्चये अभिप्रेते विभागवचनादि सर्वम् उपपन्नम्। किंच किंच क्षत्रियस्य युद्धं स्मार्तं कर्म स्वधर्मः इति जानतः तत्किं कर्मणि घोरे मां नियोजयसि इति उपलम्भः अनुपपन्नः। तस्मात् गीताशास्त्रे ईषत् अपि श्रौतेन स्मार्तेन वा कर्मणा आत्मज्ञानस्य समुच्चयः न केनचित् दर्शयितुं शक्यः। यस्य तु अज्ञानात् रागादिदोषतः वा कर्मणि प्रवृत्तस्य यज्ञेन दानेन तपसा वा विशुद्धसत्त्वस्य ज्ञानम् उत्पन्नं परमार्थतत्त्वविषयम् एकम् एव इदं सर्वं ब्रह्म अकर्तृ च इति। तस्य कर्मणि कर्म प्रयोजने च निवृत्ते अपि लोकसंग्रहार्थं यत्नपूर्वं यथा प्रवृत्तिः तथा इव प्रवृत्तस्य यत् प्रवृत्तिरूपं दृश्यते न तत् कर्म येन बुद्धेः समुच्चयः स्यात्। यथा भगवतः वासुदेवस्य क्षत्रधर्मचेष्टितं न ज्ञानेन समुच्चीयते पुरुषार्थसिद्धये तद्वत् तत्फल अभिसन्धि अहंकार अभाव तुल्यत्वात् विदुषः। तत्त्ववित् न अहं कर्म करोमि इति मन्यते न च तत्फलम् अभिसन्धत्ते यथा। च स्वर्गादि कामार्थिनः अग्निहोत्र आदि कर्म लक्षण धर्म अनुष्ठानाय आहित अग्नेः काम्ये एव अग्निहोत्रादौ प्रवृत्तस्य सामीकृते विनष्टेपि कामे तत् एव अग्निहोत्रादि अनुष्ठितः अपि न तत् काम्यम् अग्निहोत्रादि भवति। तथा च दर्शयति भगवान् कुर्वन् अपि न लिप्यते न करोति न लिप्यते इति तत्र तत्र। यच्च पूर्वैः पूर्वतरं कृतं कर्मणा एव हि संसिद्धम् आस्थिताः जनक आदयः इति तत्तु प्रविभज्य विज्ञेयम्। तत्कथं यदि तावत् पूर्वे जनकादयः तत्त्वविदः अपि प्रवृत्तकर्माणः स्युः ते लोकसंग्रहार्थं गुणागुणेषु वर्तन्ते इति ज्ञानेन एव संसिद्धिम् आस्थिताः कर्मसन्न्यासे प्राप्तेपि कर्मणा सह एव संसिद्धिम् आस्थिताः न कर्मसन्न्यासं कृतवन्त इति अर्थः। अथ ते अथ अथ न ते तत्त्वविदः ईश्वर समर्पितेन कर्मणा साधनभूतेन संसिद्धिं सत्त्वशुद्धिं ज्ञान उत्पत्ति लक्षणां वा संसिद्धिम् आस्थिताः जनकादयः इति व्याख्येयम्। एवमेव
अर्थं वक्ष्यति भगवान् सत्त्वशुद्धये कर्म कुर्वन्ति इति स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः इति उक्त्वा सिद्धिं प्राप्तस्य पुनः ज्ञाननिष्ठा वक्ष्यति सिद्धिं प्राप्तः यथा ब्रह्म इत्यादिना तस्मात् गीताशास्त्रे केवलात् एव तत्त्वज्ञानात् मोक्षप्राप्तिः न कर्म समुचितात् इति निश्चितः अर्थः यथा च अयम् अर्थः तथा प्रकरणशः विभज्य तत्र तत्र दर्शयिष्यामः तत्र एवं धर्मसम्मूढचेतसः मिथ्याज्ञानवतः महती शोकसागरे निमग्नस्य अन्यत्र अर्जुनस्य अन्यत्र आत्मज्ञानात् उद्धरणम् अपश्यन् भगवान् वासुदेवः ततः कृपया अर्जुनम् उद्दिधारयिषुः आत्मज्ञानाय अवतारयन् आह श्रीभगवानुवाच फ्रॉम हियर the second chapter shloka start that we will see on next ekadashi. Om purnamadah purnamidam purnat purnamudachyate purnasya purnamadaya purnameva vashishyate. Om shanti shanti shanti.